अथो श्रीमद्भागवत महापुराणे तृतीय स्कंधे चतुर्विंशोऽध्यायः। अथो श्रीमद्भागवते महापुराणे परमहंसायां संहितायां वैयासिक्यां तृतीय स्कंधे चतुर्विंशोऽध्यायः प्रारम्भः। प्रारम्भः श्रीमत्रोवाच निर्वेदवादिनीमेवं मनोर्दुहितरं मुनिः दयालुः शालिनी माहुः शुक्लाभिव्याहृतं स्मरन्। श्रीमैत्रोवाच निर्वेदवादिनीमेवं निर्वेदवादिनीमेवं मनोर्दुहितरं मुनिः दयालुः शालिनी माहुः शुक्लाभिव्याहृतं स्मरन्। श्रीमैत्रोवाच निर्वेदवादिनीमेवं मनोर्दुहितरं मुनिः दयालुः शालिनीम् आहुः शुक्लाभिव्याहृतं स्मरन्। श्रीऋषिवाच माखीदराजपुत्री इत्थम् आत्मनं प्रत्वनिन्दिते भगवांस्ते अक्षरो गर्भो मधुरात् संप्रपत्सते। श्री ऋषिवाच माखीदो राजपुत्रित्वम् आत्मानं प्रत्वनिन्दते माखीदो राजपुत्रित्वम् आत्मानं प्रत्वनिन्दते भगवांस्ते अक्षरो गर्भम् अधुराद संप्रपत्सते धृतो व्रतासि भद्रं ते दमेन नियमेन च तपो द्रवीण दानश्च श्रद्धयाश्चेश्वरं भजो सतयाराधितः शुक्लो वितन्वन् मामकं जसः छेत्याति हृदयग्रन्थि मौदार्जो ब्रह्मभावनः सतयाराधितः सतयाराधितः शुक्लो वितन्वन् मामकं यशः छेत्त्वा ते हृदयग्रन्थिम् औदार्जो ब्रह्मभावनः। श्रीमैत्रोवाच देवहूत्यापि सन्देशं गौरवेन प्रजापतिः सम्यक् श्रद्धाय पुरुषं कुटस्थम् अभजत् गुरुं। श्रीमैत्रोवाच देवहूत्वापि सन्देशं गौरवेन प्रजापतिः सम्यक् श्रद्धायो पुरुषं कुटस्थम् अभयद् गुरुं तस्यां बहुतिथे काले भगवान् मधुसूदनः कर्दमं वीर्यम् आपन्नो यज्ञे अग्निरिवो दारुणि अवादयंस्तदा बमुनि बादित्राणि घना घना गायन्ति त्वं स्म गन्धर्वा नृत्यन्ति अप्सरसो मुदा पेतुः सुमनसो दिव्यः खेचरैरपवर्जितः प्रषेदुश्च दिशः सर्वा अम्बांसि च मनांसि च तत्कर्दमाश्रमपदं सरस्वत्या परिसृतम् स्वयंभुवः साकं ऋषिभिर्मरीचादिभिर्भरभायत् तत्कर्दमाश्रमपदं सरस्वत्या परिसृतं स्वयंभुवः साकं ऋषिभिर्मरीचादिभिरभयात् भगवन्तं परं ब्रह्म सत्येन अंशेन शत्रुहन् तत्तो संख्यानो विज्ञप्त्वै यातं विद्वान् अजः सराट सभाजयो न विशुद्धेन चेतसा तच्चिकीर्षितं प्रहिष्व प्रहिष्यमानैरसुभिः कर्दमं चेदम् अभ्यधात् सभाजयोनो विशुद्धेन सभाजयोनो विशुद्धेन चेतसा तच्चिकीर्षितं प्रहिष्यमानैरसुभिः
कर्दमं चेदम अवबोधात् से ब्रह्मवाच तया मे अपचीतिस्तातो कल्पिता निर्बली गतः से ब्रह्मवाच तया मे अपचीतिस्तातो कल्पिता निर्बली गतः यन्मे संयोगृहे जन्मे संयोगृहे वाक्यं भगवान् मानदो मानयन से ब्रह्मवाच तया मे अपचितिस्तातो कल्पिता निर्बली कतः जन्मे संजगृहे जन्मे संजगृहे वाक्यं भगवान् मानदो मानयन एतावत्तेव शुश्रूषा कार्या पितरी पुत्रकै बाळम् इत्वानुमन्येत गौरवेन गुरोर्वचः इमा दुहितरः सत्यस्तवो वत्सो सुमध्यमः सर्गमेतं प्रभावै स्वैर्बृंहयिष्यन्ति नैकधा इमा दुहितरः सत्यस्तवो वत्सो सुमध्यमः सर्गमेतं प्रभावै स्वैर्बृंहयिष्यन्ति नैकधा इमा दुहितरः सत्योस्तवो वत्सो सुमध्यमः सर्गमेतं प्रभावैः स्वैर्बृंहयिष्यन्ति नैकधा अतःस्तं ऋषिमुख्येभ्यो यथाशीलं यथारुचि आत्मजा परि देहि अद्यो विस्तीर्णीः जसो भुवि विदाहम अद्यं पुरुषम अवतीर्णम सामायया भूतानम सेवधिं देहम विभ्रानम कपिलम मुने ज्ञान विज्ञान योगेन कर्मणाम उद्धरणो जटः हिरण्यकेशः पद्याक्षः पद्मो मुद्रा पदाम्बुजः ज्ञान विज्ञान योगेन कर्मणाम उद्धरण जटः ज्ञान विज्ञान योगेन कर्मणाम उद्धरण जटः हिरण्यकेशः पद्याख्यः पद्मो मुद्रापो मुद्रा पदाम्बुजः पद्मो मुद्रा पदाम्बुजः एषो मानवी ते गर्भं प्रविष्टः कैटभार्दनः अविद्या संशय गंथिम छिद्वाघम विचरीष्यति अयम सिद्धो गणाधीशः संख्योचार्यै सुसम्मतः लोके कोपिलः इत्याख्यं गन्ता ते कीर्ति वर्धनः से मैत्रोवाच तवाशस्यो तौ आशस्यो से मैत्रोवाच तावाशास्यो तौ आशास्यो जगत्स्रष्टा कुमारोऽयि सह नारदः हंसो हंसेन जानेन त्रिधामं परमं जजौ गते सतोद्धृतौ खत्तः कर्दमस्तेन चोदितः यतोचितं स्वदुहित्रिः प्रदात् विश्व सृजाम ततः श्रीमैत्रवाच तौ आशस्सो जगत्स्रष्टा कुमारी सह नारदः हंसो हंसेन जानेन त्रिधामं परमं जजौ गते सतोद्धृतौ खत्तः कर्दमस्तेन चोदितः यथोचितं स्वदुहित्रिः प्रदात् विश्व सृजाम ततः मरीचये कलां प्रदाद् अनसूयया मथात्रये श्रद्धया अंगिरसे अजच्छत् पुलस्तायो हवेर्भुवं पुलहायो गतिं युक्तां क्रतवे च क्रियां सतिं ख्यातिं च भृगवे अजच्छद् वसिष्ठायो ओपि अरुन्धतिं अथर्वणे अदाद् छान्तिं जया यज्ञो वितन्वते विपर्षभानो कृतोद्वहान
सदारानो समलला समलालला समलालयत अथर्वणे अदात शांतिं जया यज्ञो वितनवति विप्रशभानो कृत्वत बहानो सदारानो समलालयत ततस्ता ऋषयो खत्तः कृतोदारा निमंत्रतम प्रतिष्ठनो नंदिम आपन्यः स्वं स्वं आश्रममंडलं सचावतीर्णं त्रियोगं माज्ञायो विभुदर्शवं विविक्तो उपसंज्ञं प्रणम्मो समभासत श्री कदमवाचो अहो पापच्यमानानं निरये सैरमंगलै कालेन भूयसा नूनं प्रसीदन्ति हो देवता बहुजन्म विपक्षेन सम्मग योग समाधिना द्रष्टुं जतन्ते यतयोः सन्यागारेषु यत्पदं स एव भगवान् अद्यो हेलनं न गणजन स एव भगवान् अद्यो हेलनं न गणजन गृहेषु यातो ग्राम्यानां यः स्वानं पक्षपोषणः सीयं वाक्या सीयं वाक्यं मृतं कर्तुं सीयं वाक्यं मृतं कर्तुं अवतीर्ण ओषी मे गृहे चिकीर्षोर् भगवान् ज्ञानं भक्तानां मानवर्धनः तान्येव ते अभिरूपानि रूपानि भगवंस्तव जानी जानी च रोचन्ते सज्जनानां अरूपिणः त्वां सुरिभिस्तत्तो बुभुत्सयाध्या सदाभिबादार्हणो पादपीठम् ऐश्वर्यवैराग्यो जसो अवबोधो वीर्योश्रियं पूर्तोमहं प्रपद्ये परं प्रधानं पुरुषं महान्तं परं प्रधानं पुरुषं महान्तं कालं कविं तीव्रतां लोकपालं परं प्रधानं पुरुषं महान्तं कालं कविं तीव्रतां लोकपालं आत्मानुभूत्वानुगतो प्रपञ्चं स्वच्छन्दो शक्तिं कपिलं प्रपद्ये आस्माभिः पृच्छेयद्दो पतिं प्रजानं तयावतीर्णार्न उताप्तो कामः पति परिव्रजत् पदवीमास्थितो अहम् परिव्रजत् पदवीमास्थितो अहम् चरिष्ये त्वा हृदि जञ्जनो विशोकः श्री भगवान् उवाच मया प्रक्तं हि लोकस्य प्रमाणं सत्त्वलौकिके अथा जनी मया तुभ्यं जदवोचमृतं मुने एतत्मे एतन्मे जन्मो लोके अस्मिन् मुमुक्षूनां दुराशयत् प्रसंख्यानायो तत्यानां सन्मतायात्मदर्शने एषो आत्मपथो अव्यक्तो नष्टः कालेन भूयसा त्वं प्रवर्तयितुं तं प्रवर्तयितुं देहमिमां विद्धि मया भृतं गच्छ कामं मया पृष्ठो मयि संन्यस्तकर्मणा जित्वासु दुर्जयं मृत्युम् अमृतत्वायो मां भजो ममात्मनं स्वयं ज्योतिः ममात्मनं स्वयं ज्योतिः सर्वभूतगुहाशयम् आत्मन्नेवात्मनान्मिक्षन् विशोको अभयमिच्छसि मात्रे चाद्धत्ति किं विद्यां मात्रे चाद्धत्ति किं विद्यां समनिं सर्वकर्मणां वितरिष्ये जया चासौ भयं चाति तरिष्यति श्रीमैत्रोवाचो एवं समुदीतस्तेन कपिलेन प्रजापतिः दक्षिणे कृतो तं प्रीतो
वनमेव जगाम व्रतम स अस्थितो मौनमात्मैक शरण मुनि निस्संगो व्याचरत् क्षौनिम मनग्निरनिकेतन मनो ब्रह्मणि जुंजानो यत्तत् सदसतः परम गुणाबुभासे विगुनो एको भक्तानुभाविते निरहंकृतिर्निरममश्चो निर्द्वंद्वो समदिक् श्रदिक् प्रत्यक् प्रशांत धीर धीर प्रशांतोर्मी रिबोदधि वासुदेवे भगवती सर्वज्ञे प्रत्यगात्मनि परेण भक्तिभावेन लब्धात्मा मुक्तबंधन आत्मानं सर्वभूतेषु भगवन्तम् अवस्थितम् अपश्यात् सर्वभूतानि भगवती अपि च आत्मनि इच्छाद्देशो विहीनेन सर्वत्र समचेतसा भगवद्भक्तियोगेन प्राप्ता भगवती गतिः। इति श्रीमद्भागवते महापुराणे परमहंसायां संहितायां वैयासिक्यां तृतीयस्कन्धे कपिलेये कर्दमः प्रवज्जानाम चतुर्विंशोऽध्यायः समाप्तः। अथो श्रीमद्भागवते महापुराणे परमहंसायां वैयासिक्यां तृतीयस्कन्धे पञ्चविंशोऽध्यायः प्रारम्भः। श्रीशौनक उवाच कपिलस्तत्त्वसंख्याता भगवानात्ममायया यातो स्वयं अजः साक्षाद् आत्मप्रगप्तये निनाम। श्री सनुकुवाच कपिलस्तत्त्वसंख्याता भगवानात्ममायया यातो स्वयं अजः साक्षाद् आत्मप्रगप्तये निनाम न हि अश्वो वश्मनः पुंसाम् बरिम्नो सर्वो योगिनां विश्रुतौ श्रुतो देवस्व भूरी तृप्पन्ति मे असवः। यज्जत् विधत्ते भगवान् सच्छन्द्यात्मा आत्मो मायया तानि मे सद्दधानस्व कीर्तन्यान्यनुकीर्तयो। से सुतो वाच द्वैपायन सकस्तु एवं मैत्रेयो भगवांस्तथा प्रहेदं विदुरं प्रीतो अन्वीक्षिक्यां प्रचोदितः। से मैत्रवाचो पितरी प्रस्थिते अरण्यं मातुः प्रियो चिकीर्षया तस्मिन् बिन्दुसरे अवात्सीत् भगवान् कपिलः किल तमासीनं मकरमानं तत्तो मार्गाग्रदर्शनं श्वासुतं देवहूत्याहो धातुः संस्मरति वच। श्रीदेवहूति उवाच निर्विज्ञानितरं भुमन् असदिन्द्रियदर्शनात् येन संभाष्यमानेन प्रपन्यान्धं तमः प्रभु तस्योतं तमसो अन्धस्यो दुष्पारशाद्पारगम् सच्चक्षुर्जन्म नामन्ते लब्धं मे त्वदनुग्रहात्। श्रीदेवहूति उवाच निर्विज्ञानितरं भुमन् असदिन्द्रियदर्शनात् येनो संभासमानेन प्रपन्यान्धं तमः प्रभु तस्यो त्वं तमसो अन्धस्यो दुष्पारशाद्दुपारगम् सच्चक्षुर्जन्म नामन्ते लब्धं मे तदनुग्रहात्। या आद्यो भगवान् पुमानमीश्वरो वैभवान् किल लोकस्यो तमसान्धस्यो चक्षुः सूर्यो इबोदितः। अथो मे देवो सन्महम् अपाक्रष्टुं तम् अर्हसि अथो मे देवो सन्महम् अपाक्रष्टुं त्वम् अर्हसि जो अवग्रहो अहं ममेति इति एतस्मिन् योजितस्तया त्वं तागताहं शरणं शरण्यं सभृत्वसंसारतरोः कुठारम्
जिज्ञासयाहं प्रकृतिः पुरुषस्य नमामि सद्धर्मविदां वरिष्ठं श्रीमत्रोवाच इति स मातुर्निरवद्धमीप्सितं श्रीमत्रोवाचो इति स मातुर्निरवद्धमीप्सितं निशम्यो पुंसाम् अपवर्गवर्धनम् धियाभिनन्द्यात्मवतां सतां गतिर्बभाष ईषत्स्मितो शोभिता ननः श्री भगवान् वाच जोगो आध्यात्मिकः पुंसां मतो निःश्रेयसा यो मे अत्यन्तोपरतिर्यत्रो दुःखस्य च सुखस्य च तमीमं ते प्रवक्ष्यामि जमवोचं पुराणघे ऋषीणां शत्रुकामा शत्रुकामानां योगं सर्वाङ्गो नैपुणं चेतः खलु अस्य बन्धायो मुक्तये चात्मनो मतं गुणेषु शक्तं बन्धायो रतं वा पुंसि मुक्तये अहं ममाभिमानत्वयि कामलोभादिभिर्मलयि वीतं यदा मनः शुद्ध्यं मदुक्षं मसुखं समं अहं ममाभिमानत्वयि कामलोभादिभिर्मलयि वीतं यदा मनः शुद्ध्यं मदुक्षं मसुखं समं तदा पुरुषो आत्मानं केवलं प्रकृतिः परम् निरन्तरं स्वयं ज्योतिरनिमानम् अखण्डितं ज्ञानवैराग्ययुक्तेन भक्तियुक्तेन चात्मना परिपश्यति उदासीनं प्रकृतिं च हतोयसं न युञ्जमानया भक्त्या भगवति अखिलात्मनि सदृशो अस्ति शिवः पन्था योगिनां ब्रह्मसिद्धये प्रसङ्गमजरं पासम् आत्मनः कवयो विदुः स एव सदुसुकृतमक्षधारमपावृतं तितिक्षवः कारुणिकः सुहृदः सर्वदेहिनाम् अजातशत्रवः शान्तः साधवः साधुभूषणा मय्यनन्येन भावेन भक्तिं कुर्वन्ति ये धीरं मत्कृते त्यक्तकर्मणः त्यक्तसज्जनबान्धवः मदाश्रयः कथामृष्टा शृण्वन्ति कथयन्ति च तपन्ति विविधास्तापा नैतान् मद्गतचेतसः त एत साधवः स्वाध्यी सर्वसङ्गो विवर्जितः सङ्गस्तेषु अथोतिपार्थो सङ्गदोषहराहिते सतां प्रसङ्ग्याद् मम वीर्यसंविदो भवन्ति हृत्कर्णरसायना कथः तज्जोशनद् अश्वापवर्गवत्मनि श्रद्धा रतिर्भक्तिरनुक्रमिष्यति भक्त्या अपमान यातु विरागो ऐन्द्रियाद्दृष्टो श्रुतात् मद्रचनानु चिन्तया भक्त्या अपमानो यातु विरागो ऐन्द्रियाद्दृष्टो श्रुतात् मद्रचनानु चिन्तया चित्तस्य यत्तो चित्तस्य यत्तो गृहणे योगयुक्तो याति शति ऋजुभिर् योगमार्गै अशोवेयम् अशेवेयम् अशेवेयम् अशेवययम् असेवययम् असेवययम् प्रकृतेर्गुणानां ज्ञानेन वैराग्यविजृम्भितेन योगेन मय्यत् पिताया च भक्त्या मां प्रत्यगात्मनं मिहावरुन्धे मिहावरुन्धे श्रीदेवो हुतिवाच काचित् त्वयि उचिता भक्ति श्रीदेवो हुतिवाच काचित् त्वयि उचिता भक्तिः काचित् त्वयि उचिता भक्तिः कीदृशी ममो गोचरा जया पदं ते निर्वाणम् अञ्जसाम् अञ्जसान्वस्नवाहम् अस्नवाहं श्रीदेवहूतिर्वाच काचित् त्वयि उचिता भक्तिः कीदृशी मम गोचरा जया पदं ते निर्वाणम् अञ्जसा
अन्वाश्रवा अहम श्री देवहुतुर्वाच काचित् त्वयि उचिता भक्ति कीदृशी मम गोचरा जया पदं ते निर्वाणम अंजसा अन्वास्नवा अहम जो योगो भगवद् बानो निर्वाणार्थोस्तयोदितः कीदृशः क्वति चांगानि यतोस्तत्यावबोधनम् तदेतत्मे बिजानीहि यताहं अंधधीर्हरे सुखं बुद्धेय तदेतन्मे बिजानीहि यताहं अंधधीर्हरे तदेतत्मे बिजानीहि यताहं अंधधीर्हरे सुखं बुद्धेया दुर्बोधम जोषा भवनु भवदनु गृहात् श्री मैत्रोवाचो विदित्वार्थं कपीलो मातुरित्यं जातस्नेहो यत्रो तन्वाभियातः तत्तम नायम यत् प्रवदन्ति सांख्यम प्रवाचो वै भक्ति वितान योगम श्री भगवान वाचो देवानां गुणलिंगानां मनुश्रोविक कर्मणां सत्तो एवैक मनसो वृत्ति स्वाभाविकितुया श्री भगवान वाचो देवानां गुणलिंगानां अनुश्रविक कर्मणां सत्यो एवैक मनसो वृत्ति स्वाभाविकितुया अनिमित्वा भगवती भक्ति सिद्धिर्गरीयसी जरयत्तासु या कोशं निर्गिण्यं मनलो यथा नैकात्मतां मे स्पृहयन्ति केचित् मत्पादो सेवाभिरता मदा मदीहा नैकात्मतां मे स्पृहयन्ति केचित् पाद सेवा विरता मदीहा जे अन्न अन्नतो भागवतः प्रसज्यो सभा जयन्ते मम पौरुषाणि पश्यन्ति ते मे रुचिराणि अम्बु संतोः प्रसन्नो वक्ता अरुणलोचनानि पश्यन्ति ते मे रुचिराणि अम्बु संतोः प्रसन्नो वक्ता अरुणलोचनानि रूपाणि दिव्यानि वरो प्रदानि स्वाकं वाचं स्पृहणीयां वदन्ति स्पृहणीयां वदन्ति त्वैर्दर्शनीया वयवैरुदारहासो हासे क्षिता वामसुक्त्वै हृतात्मनो हृतो प्राणांशो भक्तिरनिच्छतु गति मन्वीं प्रयुङ्क्ते अथो विभूतिं मम मायया चीतामैसर्जं मष्टाङ्गमनु प्रवृत्त्वं श्रियं भागवतीं बास्पृहन्ति श्रियं भगवतीं बार्हस्पृहन्ति श्रियं भागवतीं बार्हस्पृहन्ति भद्रां परस्वमी ते अश्नुवते तु लोके न कर्हिचित् मत्पराः सन्तरूपे नेङ्क्षन्ति नो मे निमिषलेडी हेतिः येषामहं प्रियो आत्मा श्रुतश्च सखा गुरुः सुहृदो दैवमिष्टम् इमं लोकं तथैवामूनात्मनम् उभयायिनम् इमं लोकं तथैवामूमाम् आत्मनम् उभयायिनम् इमं लोकं तथैवामूमात्मनम् उभयायिनम् आत्मानम् अनुजे चेह जे रायः पशवो गृहा
विसृज्यो सर्वान्ननं अन्यांश्च मामेवं विश्वतो मुखं भजन्ति अनन्या भक्त्या तानो मृत्यो रति पारये विसृज्य सर्वान् अन्यांश्च मामेवं विश्वतो मुखं भजन्ति अनन्या भक्त्या तानो मृत्यो रति पारये नान्नत्रो मद्भगवतो प्रधानपुरुषेश्वरात् आत्मनः सर्वभूतानां भयं तीव्रं निवर्तते मद्भयाद् भाति भातु अयं सूर्यः स्तपति मद्भयात् वर्षति इन्द्रो दहति अग्निर्मृत्युश्चरति मद्भयात् ज्ञानविज्ञानयुक्तेन भक्तियोगेन योगिनः क्षेमायुपादमूलं मे प्रविशन्ति अकुतो भयम् एतावनेव लोके अस्मिन् पुंसां निःश्रेयसोदयः तीव्रेण भक्तियोगेन मनो मय्यार्पितं स्थिरम् इति श्रीमद्भागवते महापुराणे परमहंसां संहितायां वैयासिक्यां तृतीयस्कन्दे कपिलेये भक्तियोगो नाम पञ्चविंशोऽध्यायः समाप्तः। अथो श्रीमज्जी इत अथो श्रीमद्भागवी महापुराणे तृतीयस्कन्दे अथो श्रीमद्भागवी महापुराणे तृतीयस्कन्दे षोडशोऽध्यायः श्री भगवान उवाच। अथो ते संप्रवक्ष्यामि तत्यानं लक्षणं पृथक् यद्विदित्वा विमुच्येत पुरुषः प्रकृतै गुणै ज्ञानं निःश्रेयस्वार्थाय पुरुषस्वात्मदर्शनं जदाहुर्वर्णये तत्ते हृदयगन्तिभेदनम् अनादिरात्मा पुरुषो निर्गुणः प्रकृतिः परः प्रत्यग्धाम स्वयं ज्योतिर्विश्वं येन समन्वितं स एष प्रकृतिं सूक्ष्मां स एष प्रकृतिं सूक्ष्मां दैवीं गुणमयीं विभुः जदृच्छयोपगताम् अभ्युपद्धतलीलया गुणैर्विचित्रा सृजतीं स्वरूपः प्रकृतिं प्रजः विलक्ष्य मुमुहे सद्यः स इहो ज्ञानगुहया एवं पराभिधानेन कर्तृत्वं प्रकृतिः पुमान कर्मसु क्रियमानेषु गुणैरात्मनि मन्नते तदस्य संस्थितिर्बन्धः पारतन्त्रञ्च तत्कृतं भवत्कर्तुरीशस्य साक्षीन निवृत्त्वात्मनः कार्योकारणकर्तृत्वे कारणं प्रकृतिं विदुः भक्तित्वे सुखदुःखानां पुरुषं प्रकृतिः परं श्रीदेवहूति उवाच। प्रकृतिः पुरुषस्वापि लक्षणं पुरुषोत्तम ब्रूहि कारणयोरस्य सदसच्च यदात्मकम् श्री भगवान वाच। यत्तत्त्रिगुणमव्यक्तं नित्यं सदसदात्मकं प्रधानं प्रकृतिं प्राहुरविशेषं विशेषवत् पञ्चभिः पञ्चभिर्ब्रह्म चतुर्भिर्दशभिस्तदा तथा एतच्चतुर्विंशतिकं गणं प्रधानिकं विदुः महाभूतानि पञ्चैव भूराप अग्निर्मरुन्नवः तन्मात्राणि च तावन्ति गन्धादीनि मतानि मे इन्द्रियाणि दशु श्रोत्रं तग् दृग्रसनानासिका वाको करौ चरणौ मेद्रं पायुर्दशम उच्यते मनोबुद्धिरहङ्कारो चित्तम् इति अन्तरात्मकम् चतुर्धा लक्षन् लक्षते भेदो वृत्त्वा लक्षणरूपया एतावनेव संख्यातो ब्रह्मणः सगुणस्य च सन्निवेशो मया प्रोक्तो यः कालः पञ्चविंशकः प्रभावं पौरुषं प्राहु कालो मेके यतु भयम् अहंकारो विमूढस्य कर्तुः प्रकृतिमीयुष
प्रकृतिर्गुणसमस्यो निर्विशेषस्यो मानवी चेष्टा यतो स भगवान कालो इतियो इत्युप उपोक्षितः अन्तः पुरुषरूपेण कालरूपेण यो वहि समन्त्वेतेष सत्यानं भगवानात्ममायया दैवाद्खुवितो धर्मिण्यां सस्यां जोनौ परपुं परःपरः पुमान् आधत्तवीर्यं स असूतो महत्तत्त्वं हिरण्मयं विश्वमात्मगतं व्यञ्जन् कुटस्थो जगदङ्कुरः स तेजसा पिबत् तीव्रम् आत्मोपस्रापणं तमः यत्तत् सत्त्वगुणं सच्चं शान्तं भगवतो पदं जदाहुर्वासुदेवाख्यं चित्यं तन्महदात्मकं सच्छत्यं अविकारित्वं शान्त्यं सन्तत्त्वम् इति चेतसा सच्छत्यं अविकारित्यं सन्तत्त्वम् इति चेतसः वृत्तिभिर्लक्षणं प्रोक्तं यथा अपां प्रकृतिः परा महत्त्वात् विकुर्वनाद् भगवत् वीर्यः संभवात् क्रियाशक्तिरहंकारो स्त्रीभेदः समपद्धतो वैकारिको तैजसश्च तामसश्च यतो भव मनसश्चेन्द्रियाणाञ्च भूतानां महतामपि सहस्रशीर्षं साक्षाज्जम् अनन्तजमनन्त प्रचक्षति सङ्कर्षणाक्षं पुरुषं भूतेन्द्रियो मनोमयं कर्तृत्वं करणत्वञ्च कार्यत्वञ्चेति लक्षणम् संतो घोरो विमूढत्वमिति वाश्वाद् अहंकृतेः वैकारिकाद् विकुर्वनात् मनःस्तत्त्वं मया यतो यत्संकल्पो विकल्पाभ्यां वर्तते कामसंभवः यद्विदुहि निरुध्याख्यं याद् विदुहि निरुध्याख्यं याद् विदुह्य निरुध्याख्यं ऋषिकानामधीश्वरं शारदेन्दीवरस्वामं संग्राध्यं योगिभिः स्वनै त्वय्यसात्तु विकुर्वनात् बुद्धितत्त्वं महुत्सति द्रव्यस्फुरण विज्ञानम इंद्रियाणाम मनोग्रह संशयो अथो विपर्यासो निश्चयो श्रुतिरेव च शापो इत्युच्यते बुद्धिर्लक्षणं वृत्तितः पृथक् त्वय्यसा दीनेन्द्रियान्येव क्रियाज्ञान विभागसः प्राणस्य हि क्रियाशक्तिर् बुद्धेर विज्ञान शक्तिता तामसाच्च विकुर्वनात् भगवद् विरजचोदितात् शब्दो मात्रम् अभूत् तस्मात् नवः शत्रुस्तु शब्दगम अर्थाश्रयत्वं शब्दस्य द्रष्टुर्लिङ्गत्वमेव च तन्मात्रञ्च नवोऽसौ लक्षणं कवयोः विदुः भूतानां छिद्रोदात्रित्वं बहिरन्तरमेव च प्राणेन्द्रियात्मोधिष्णत्वं नवसो वृत्तिलक्षणं नवसो शब्दतन्मात्रात् कालगत्या विकुरवतः स्पर्शे अभवत्ततो वायुस्त्वक् स्पर्शस्य च संग्रह मृदुत्वं कठिनत्वञ्च शैत्यम् उष्णत्वमेव च एतत् स्पर्शस्य स्पर्शत्वं तन्मात्रं नवस्वतः
चालनम बुहनम प्राप्तिर नेतृत्व द्रव्यो शब्दयो चालनम बुहनम प्राप्तिर नेतृत्व द्रव्यो शब्दयो शर्मेन्द्रियानाम आत्मत्वं वायुः कर्माभिलक्षणं वायोश्च स्पर्शतन्मात्राद् रूपं द्वैवो द्वैवेरितात् अभूत् समुत्थितं ततश्चेज्जक्षुरूपोपलम्बनं वायोश्च स्पर्शतन्मात्राद् रूपं द्वैवेरितादभूत् समुत्थितं ततः स्तेयश्चक्षुः रूप उपलम्बनं द्रव्याकृतित्वं गुणता व्यक्ति संस्थात्वमेव च द्रव्याकृतित्वं गुणता व्यक्ति संस्थात्वमेव च तेयस्त्वं तेयसः स्वाधी रूपमात्रस्य वृत्तयोः दोतनं पचनं पानं मदनं हिममर्दनं तेजसो वृत्तयस्तु एतः शोषणं खुत्तीडेव च रूपमात्राद् विकुर्वनात् तेजसो दैवश्चोदितात् रसो मात्राम् अभूत् तस्माद् अम्बो जिह्वा रसग्रह कसायो मधुरस्तिक्तो कट्वाम्लो इति नैकधा भौतिकानां विकारेण रसो एको विविद्धते क्लेदनं पिंडनं तृप्तिः प्राणपायनोदनं क्लेदनं पिंडनं तृप्तिः प्राणपायनोदनं क्लेदनं पिंडनं तृप्तिः प्राणोपायानोन्दनं तापापनोदो भूयोस्त्वं अम्बसो वृत्तयस्तिमः रसो मात्राद् विकुर्वनाद् अम्बसो दैवचोदितात् गन्धो मात्रमभूत् तस्मात् पृथ्वी घ्राणं घ्राणस्तु गन्धगः करम्भपूतिर्सौरभ्यो शान्तोग्रामलादिभिः पृथक् द्रव्यावयवैषम्याद् गन्धः एको विविद्धते भावनं ब्रह्मणः स्थानं धारणं सद्विशेषणं सर्वोषत्वगुणद्भेदः पृथिवीवृत्तिलक्षणम् नभो गुणो विशेषो अर्थो जस्सो तच्छत्रम् उच्यते नभो गुणो विशेषो अर्थो जस्सो तच्छत्रम् उच्यते वायोर्गुणो विशेषो अर्थो यस्सो तत्स्पर्शनम् विदुः तेजो गुणो विशेषो अर्थो जस्सो तच्चक्षुरुच्यते अम्बो गुणो विशेषवार्थो जस्सो तद्रशनं विदुः भूमेर्गुणो विशेषवार्थो यस्सो घ्राणः स उच्यते परश्च दृश्यते धर्मो हि अपरस्मिन् समन्वयात् अतो विशेषो भावानां भुवो भूमौ एव उपलभ्यते परश्च सदृशे धर्मो हि अपरस्मिन् समन्वयात् ततो विशेषो भावानां भूमौ एवोपलभ्यते एतान्यो संहृत्यो यदा महदादीनि सप्तो वै कालो कर्म गुणोपेतो जगदादिरूपाविशत् ततःस्तेनानुवृद्धेभ्यो युक्तेभ्यो अण्डम् अचेतनम् उत्थितं पुरुषो यस्माद् मुदोत्तिष्ठात् अशो विराट् ततःस्तेनानुवृद्धेभ्यो
युक्तेभ्यो अंडोमाचेतनम उत्थितम पुरुषो यस्माद् उदोतिष्ठत असो विरात एतद् अंडं विशेषाक्षं क्रमो वर्धय दशत्वरै तोया देवी परितं प्रधानेना वृतेर बहि यत्रो लोकोपितानो अयम रूपं भगवतु हरे हिरण्मया दंडकोशात् उत्थायो सलिले शयात् तमा विश्वो महादेवो बहुधा निर्विभेदोक्षम हिरण्मयाद अंडकोशाद उत्थायो सलिले शयात् तमा विश्वो महादेवो बहुधा निर्विभेदोक्षम निरभिदताशो प्रथमं मुखं वाणी ततो अभवत् बाण्या बन्ही रथो नासे प्राणो तो घ्राणो एतयोः घ्राणद् वायुरभिद् घ्राणद् वायुरभिद्देताम् अक्षिणी चक्षुरेतयोः तस्मात् सूर्यो नभिद्येताम् तस्मात् सूर्यो नभिद्येताम् कर्णो शत्रुं ततो दिशा निर्विभेदो विराजस्त्वग्रोमो निर्विभेदो विराजस्त्वग्रोमो सुष्णुस्मादयोस्ततः निर्विभेदो विराजस्त्वग्रोमो अश्मस्वा अश्मस्रादयोस्ततः निर्विभेदो विराजस्त्वग्रोमो सुष्णुस्रा सुष्मस्रादयोस्ततः निर्विभेदो विराजस्त्वग्रोमो अश्मस्रादयोस्ततः ततः औषधयश्चासनो सृष्णं निर्विभिदेततः रेतः तस्माद् आपो आसनो निर्विद्धतो वै गुदम् गुदादपानो अपानात् अपानाच्च मृत्युर्लोको भयंकरः हस्तौ च निरभिद्येतां बलं ताभ्यां ततः स्वराट् पादौ च निरभिद्येतां गतिस्ताभ्यां ततो हरिः नाड्यो अशो निरभिद्दन्तो ताभ्यो लोहितमाभृतं नदस्ततः समभवत् नूदरं निरभिद्दतो खुत्पिपासे ततः श्वातं समुद्रस्त्वेतयोरभूत् अथाशो हृदयम् अथाशो हृदयं भिन्नं हृदयात् मनो उत्थितं मनसश्चन्द्रमा यातो बुद्धिर्गिराङ्पतिः अहंकारोस्ततो रुद्रश्चित्यं चित्तस्ततो अभवत् एते हि अभ्युत्थिता देवा नैवाश्वत्थापनि असकन् एते हि अभ्युत्थिता देवा एते हि अभ्युत्थिता देवा नैवाश्वत्थापनि असकन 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 पुनराबिविशु ख्यानि तमोत्थापयितुं क्रमात् बह्नीर्वाचा मुखं भेजे नोदतिष्ठत् तदा विराटो घ्राणेन नसिके वायोर्नोदतिष्ठत् तदा विराटो अक्षिणी चक्षुषादित्यो नोदतिष्ठत् तदा विराटो श्रोत्रेण कर्णौ च दिशो नोदतिष्ठत् तदा विराट् तचं रोमोभिरोषधो तचं रोमभिरोषध्यो तचं रोमभिरोषध्यो नोदतिष्ठत् तदा विराट्
ऋतुषा शिष्णम आपस्तु नोदतिष्ठत तदा विराट गुदम मृत्युरपानेन नोदतिष्ठत तदा विराट हस्तौ इंद्रो बलेन्नैव नोदतिष्ठत तदा विराट विष्णोर्गत्वैव चरणौ नोदतिष्ठत तदा विराट नारीर्नद्दो लहितेन नोदतिष्ठत तदा विराट कुत्तीड़ाभ्याम उदरम सिंधुर्नोदतिष्ठत तदा विराट हृदयम मनसा चंद्रो नोदतिष्ठत तदा विराट बुद्ध्या ब्रह्म्यापि हृदयम नोदतिष्ठत तदा विराट रुद्रो अभिमत्या हृदयम नोदतिष्ठत तदा विराट चित्तेन हृदयम चैत्यः क्षेत्रज्ञः प्रविशद यदा विराट तदैव पुरुषः सलिलात् उदतिष्ठत यथा प्रसुप्तं पुरुषं प्राणेन्द्रियो मनोधियः प्रभवन्ति विना येन नोत्थापयति प्रभवन्ति विना येन नोत्थापयत्तुम् ओजसा यथा प्रसुप्तं पुरुषं प्राणेन्द्रियो मनोधियः प्रभवन्ति विना येन नोत्थापयत्तुमोजसा तुमोजसा तमस्मिन् प्रत्यगात्मनं धिया योग प्रवृत्तया भक्त्या विरक्त्या ज्ञानेन विविच्यात्मनि चिन्तयेत् इति श्रीमद्भागवते महापुराणे परमहंस्यां संहितायां वैयासिक्यां तृतीयस्कन्धे कपिलेये तत्तो समाम्नायो नामो षोडशोऽध्यायः समाप्तः अतः श्रीमद्भागवत महापुराणे परमहंसं संहितायां परमहंसां संहितायां वैयासिक्यां तृतीयस्कन्धे सप्तविंशोऽध्यायः प्रारम्भः श्री भगवान् उवाच प्रकृतिस्तयोऽपि पुरुषो नाज्यति प्रकृतैर्गुणैः अविकाराद् अकृतित्वात् निर्गुणत्वाद् जरार्कवत् श्री भगवान् उवाच प्रकृतिस्तयोऽपि पुरुषो नाज्यति प्रकृतैर्गुणैः अविकाराद् अकृतित्वात् निर्गुणत्वाद् जरार्कवत् स एषो जर्हि प्रकृतिर्गुणेषु अभिविषज्यते अहंकारो विमूरात्मा कर्ता अहम् इति मन्नति तेनो संसार पदवीम अवसो अभ्यत्व निवृत्तः प्रासंगी कोई कर्म दोषई सदसद मिश्रजो निसु अर्थे ही अविद्यमाने उपि संसितिर्न निवर्तते अर्थे ही अविद्यमाने उपि संसितिर्न निवर्तते धायतो विषयान अस्यो धायतो विषयान अस्यो स्वप्ने अनर्थागमो यथा अतएव शनैश्चित्तं प्रसक्तमसतां पति भक्तियोगेन तीव्रेण विरक्त्या च नयेत् वशं जमादिभिर्जोगपथैरभसन् सद्रयान्वितः मयि भावेन सत्येन मत्कथा श्रवणेन च सर्वभूतसमत्तेन निर्वैरेण प्रसंगतः ब्रह्मचर्येण मौनेन सधर्मेण महीयसा जदृच्छयोपस्थितेन संतुष्टो मितभङ्गमुनिः विविक्त शरणो शांतो मैत्रेयो करुणो आत्मवान सानुबंधे च देहि अस्मिन् अकुर्वन् असदाग्रहम् ज्ञानेन दृष्टतत्त्वेन प्रकृतिः पुरुषश्च निवृत्तबुद्ध्यवस्थानो दूरीभूतानि अदर्शनः निवृत्तबुद्धावस्थानो दूरीभूतान्योदर्शनः उपोलभ्यात्मनात्मनं चक्षुषेर्बार्कोमात्मदृक्
मुक्तलिंगम सदा भासम असति प्रतिपद्धति सतो बंधुम असच्चक्षु सर्वानुश्रुतमादयम् यथा जलस्थ अभासः स्थलस्थेनावदिष्यति शाभासेन यथा सूर्यो जलस्थेन दिवि स्थितः एवं तीव्रित अहंकार भूतेन्द्रियो मनोमयै साभासैर्लक्षितेन अनेन सदाभासेन सत्रदिक् भूतो सूक्ष्मेन्द्रियो मनो बुद्धादिषु निद्रया भूतो सूक्ष्मेन्द्रियो मनो बुद्धादिषु इहो निद्रया भूतो सूक्ष्मेन्द्रियो मनो बुद्ध्यादिषु इहो निद्रया लीनेषु अशति यस्तत्रो विनिद्रो निरहंक्रिय अन्नो मानः स्तदात्मनं मनस्तो नष्टवद्मृषा नष्टे अहंकरणे द्रष्टा नष्टवित्तो मिवातुरः एवं प्रत्यवमिश्वासोभमात्मनं प्रतिपद्धति एवं प्रत्यवमिश्वासावात्मनं प्रतिपद्धति एवं प्रत्यवमिश्वासावात्मनो प्रतिपद्धति साहंकारस्य दुर्भस्य यो अवस्थानम् अनुग्रह सिद्धेवहुतिर्वाचो पुरुषं प्रकृतिर्ब्रह्मन् न विमुञ्चति कर्हिचित् अन्योन्यापाश्रयत्वाच्च नित्यत्वाच्च न अनयो विभो यथा गन्धस्य भूमिश्च न भावो व्यतिरेकतः अपाङ्गरसस्य च यथा तथा बुद्धेः परस्य च अकर्तुः कर्म बन्धो अयं पुरुषस्य यथाश्रयो गुणेषु सत्सु प्रकृतेः कैवल्यं तेषु अतः कथं कश्चित्तत्त्वमर्षेण निवृत्तं भयमुल्बनम् अनिवृत्तो निमित्तत्वात् पुनः प्रत्यवतिष्ठति श्री भगवान वाच अनिमित्त निमित्तेन सधर्मेण अमलात्मना श्री भगवान वाच अनिमित्त निमित्तेन सधर्मेण अमलात्मना तीव्रया मयि भक्त्या च श्रुतो संहृतया चिरं ज्ञानेन दृष्टत्वेन वैराग्येन बलीयसा तपोयुक्तेन योगेन तीव्रेणात्मसमाधिना प्रकृति ही पुरुष सेह दह्यो माना तु अहर्निशम तिरो भवित्री सनकोईर अग्नेर जोनी रीवो वरणी भुक्त भोगा परित्यक्ता दृष्ट दोषा च नित्यसः नेश्वरस्वा शुभम धत्ते से महिम्नि स्थितस्य च यथा हि अप्रतिबुधस्य पश्रापो बहव अनर्थभित् स एव प्रतिबुधस्य न विमोहायो कल्पते एवं विदितः तत्त्वस्य प्रकृतिर्मयि मानसं जुञ्जतो नापो कुर्वतो आत्मा रामस्य कर्हिचित् जदैवं अध्यात्मरतः कालेन बहुजन्मना सर्वत्रो यातो वैराग्यो आब्रह्म भवनात् मुनिः मद्भक्तो प्रतिबोध्यार्थो मत्प्रसादेन भूयसा निःश्रेयसं संस्थानं कैवल्याख्यं मदाश्रयम् प्राप्नोति इह अंजसा प्राप्नोति इह अंजसा वीरः सदृशा छिन्न संशयो यद्गत्वा न निवर्तेत योगी लिंगो विनिर्गमे
जदा न जोगी उपोचितासु चेतो मयासु सिद्धस्य विसज्जति अंगो अनन्न हेतुषु अथो मे गति स्वाद अत्वांतिकी यत्रो न मृत्युहासः। इति श्रीमद्भागवत जी महापुराण परमहंसां संहितायां तृतीय स्कंदे प्रकृति विवेको नाम सप्तो विंशोऽध्यायः समाप्तः। अथो श्रीमद्भागवत जी महापुराण परमहंसां संहितायां वैयासच्चां तृतीय स्कंदे अष्टाविंशोऽध्यायः प्रारंभः। श्री भगवान उवाच योगस्य लक्षणं भक्षे सबीजस्य निपात्मजे मनो जेनैव विधिना प्रसन्नं याति सत्पथं। श्री भगवान वाच योगस्य लक्षणं भक्षे सजीवस्य निपात्मजे मनो जेनैव विधिना प्रसन्नं याति सत्पथे सधर्माचरणं शक्त्या विधर्माच्च निवर्तनं दैवात्लभ्येन संतोषो आत्मविचरणार्चनं ग्राम्यधर्मो निवृत्तिश्च मोक्षधर्मो रतिस्तथा मितो मेध्यादनं शश्यत् विविक्तो क्षेमसेवनम् अहिंसा सत्यम् अस्तेयम् जावदार्थो परिग्रह ब्रह्मचार्यं तपः शौचं स्वाध्यायो पुरुषाचनम् मौनं सदासनजयोस्तैयम् प्राणयोः शनैः प्रत्याहारश्चेन्द्रियाणां विषयाद मनसा हृदि साधिष्णानामेकदेशे मनसा प्राणधारणम् वैकुण्ठलीलाभिधानं समाधानं तथात्मनः एतैरन्यैश्च प्रतिभिर्मनो दुष्टमशत्पथं बुद्ध्या युञ्जितो शनकैर्जितो प्राण हि अतन्द्रितः शुचौ देशे प्रतिष्ठापो विजितासनोऽऽसनम् तस्मिन् स्वस्तिकमासीन ऋजुकायः समभषेत् प्राणस्य शोधयेत् मार्गं पुरकुम्भकरे चकै प्रतिकूलेन वा चित्यं यथा स्थिरं अचञ्चलं मनो अचिराद् सात् विरजं जीतसासस्य योगिनः वैयाग्निभ्यां यथा लोहं धात्मं तैयति वैमलं प्राणामायैर्दहेद्दोषानुधारणाभिश्चोकिलविषाण प्रत्याहारेण संमार्गाणो ध्यानेनाधनेनानीश्वरानुगुणानो प्राणामायैर्दहेद्दोषानुधारणाभिश्चोकिलविषाणो प्रत्याहारेण संसर्गाणो ध्यानेनानीश्वरानुगुणानो जदा मनः सुविरजं योगेन सुसमाहितं काष्ठां भगवतो ध्यायत् सनासाग्रावलोकनः प्रसन्नवदनां भोजं पद्मगर्भारुणेक्षणं नीलोत्पलोद्दलश्यामं शङ्खचक्रगदाधरं लसत्पङ्कजकिञ्जल्कोपीतकौशेयवाससं
श्रीवत्स वक्षसं भ्रायत कौस्तुभा मुक्तुकंदरम मत्तो दिरीफुकलया परितं वनमालया परार्धहारबलयो किरीटांगोदो नूपुरम कांची गुणोल्लसत श्रोणीं हृदयांभोजो विस्तरम दर्शनीयतमं शांतं मनोनयनवर्धनम् अपिव्यदर्शनं सस्यत् सर्वलोकनमस्कृतं संत्यं वयसी कैशोरे भृत्वानुग्रहकातरं कीर्तन्यतीर्थजससं पुण्यश्लोको यशस्करं ध्यायेद्देवं समग्रांगं यावत् न चाब्यते मनः स्थितं व्रजन्तमासीनं शयानं वा गुहाशयम् प्रेक्षो निये हितं धायच्छुद्ध भावेन चेतसा तस्मिन् लब्ध पदं चित्तं तस्मिन् लब्ध पदं चित्यं सर्वावयव संस्थितं विलक्षैकत्रो संजुञ्जाद् अंगे भगवतु मुनिः संचिन्तयेद् भगवतश्चरणारविन्दं वज्रांकुशध्वजो सरोरुहालाञ्छनाढ्यम् उत्तंगरक्तो विलसाद् नखो चक्रवालो ज्योत्स्नाभिराहितो महद्हृदयांधकारं जत्सौच निःसृतपवरो प्रविपसरित्पवरदकेण जत्सौच निःसृतसरितपवरदकेण तीर्थेण मूर्धि अधिकृतेन शिवः शिवाभूत् जत्सौच निःसृतसरितपवरदकेण तीर्थेन मूर्धि अधिकृतेन शिवः शिवाभूत् धातुर्मनः समलशैलनिःसृष्टवैरं ध्यायेच्चिरं भगवच्चरणारविन्दम् जानुद्वयं जलजलोचनया जनन्या लक्षाखिलस्य सुरवन्दितया विधातुः उर्वोर्निधायो करपल्लवोरोचिसा यत्संलालितं हृदि विभोरभवस्य कुर्यात् उरु सुपर्णभुजयोरोधि शोभमान भुजोनिधि अतोषिका कुसुमाभासो उरु सुपर्णभुजयोरधि शोभमानो भुजोनिधि अतोषिका कुसुमाभासो उरु सुपर्णभुजयोरधि शोभमान भोजनिधि अतोषिका कुसुमाभासो व्यालम्बीपितो वरवाससी वर्तमान काञ्चीकलापोपरिरम्भी नितम्बबिम्बं नाभिरदं भुवनकोशो गुहोदरस्थं यत्रात्मजोनिर्धिशनाखिलोकपद्मं बूढं हरिमणिवृषं वृषहस्तनयोरमुष्योधायेद्वयं विशोदहारो मयूखगौरं नाभिरदं भुवनकोशगुहोदरस्थं यत्रात्मजोनिर्धिशनाखिलोकपद्मं बूढं हरिमणिवृषहस्तनयोरमुष्योधायेद्वयं विशदहारो मयूखगौरं वक्षोरधिवासो मृषभस्य महाविभूतेः पुंसां मनोनयनो निवृत्तिरमादधानं कण्ठं च कौस्तुभो मणिरोधिभूषणार्थं कुर्याद् मनस्वाखिलोकनमस्कृतस्य बाहूंश्च मन्दरगिरेः परिवर्तनेन निर्निक्तबाहुवलयानधिलोकपालान् संचिन्तयेद् दशो शतारं मसज्जति यः शङ्खं च तत्करो सरोरुहस् राजहंसं कौमा कौमोदकिं भगवतो दयितं स्मरेत
दिग्धामराती भटो श्रोणितो कर्दमेन मालाम मधुव्रतो बरूतो गिरोपघुष्टां चैत्यस्य तत्तममलं मणिमस्कंठे भृत्वानुकंपितो धियेय भृत्वानुकंपितो धियेह गृहीतमूर्तेः संचिन्तयेद् भगवतो वदनारविन्दम्। जाद् विस्फुरत् मकर कुण्डलबलगितेन विद्योतीतामलोकोपलोमुदारनाशम्। जत्श्रीनिकेतो मलिभिः परिशेब्यमानम् भूत्वा स्वया कुटिलो कुंतलो वृंदजुष्टम् मीनदयाश्रमम् अधीक्षिपाद् अब्जनेत्रम् धायेत् मनोमयो मतन्द्रितमुल्लसद्भ्रु तस्यावलोकम् अधिकं कृपयाति घोरो तापत्रयोपशमनायो निःसृष्टमक्ष स्निग्धो स्मितानुगुणितं विपुलप्रसादं धायच्चिरं विततभावनया गुहायं हांसं हरेरवनताखिललोकतीव्रो शोकाश्रुसागरो विशेषोणमति उदारम् हासं हरेरवरताखिललोकोत्तिब्रशोकाश्रुसागरो विशेषणमति उदारम् सन्मोहायो रचितं निजमाययस्व भ्रूमण्डलं मुनिकृते मकरध्वजस्य ध्यानायनं प्रहसितं बहुलाधरोष्टभासारुणात्तोत्तोनुर्दिजो कुन्दपङ्क्ति धायेत् सदर्हो कुहरे अवसितस्य विष्णोर्भक्ताद्रयार्पितमनान पृथक् दिदृक्षेत् एवं हरो भगवती प्रतिलभ्य भावभक्त्या द्रवद्हृदयो उत्पुलकः प्रमोदात् औत्कण्ठ बाष्पकलया मुहुरर्दमानस्तच्चापि चित्तभरिशं सनकैर्विजुङ्क्ते मुक्ताश्रयं जर्हि निर्विषयं विरक्त्यं निर्वाणमिच्छति मनः सहसा यथार्चि आत्मानमत्रो पुरुषोऽव्यावधानमेकमन्निक्षते प्रतिनिवृत्तगुणप्रवाह सोऽपि एतया चरमया मनसा मनसो निवृत्त तस्मिन् महिम्नोभूषितः सुखदुःखबाह्ये हेतुत्वम् ओपि असति कर्तरी दुःखयोर्यत् स्वात्मनो विधत्तो उपलब्धो परात्मकाश्च देहञ्च तां न चरमः स्थितमुत्थितं वा सिद्धो विपश्यति यतो अद्धगमत्स्वरूपं दैवादपेतमथो दैववशादुपेतं वासो यथा परिष्कृतं मदिरा मदान्ध।
देहो योपि दैव वसगो देहो योपि दैव वसगो खलु कर्म यावत् सारंभकं प्रति समीक्षतो एव सानो स्वासु दैवो योपि दैव वसगो देहो योपि दैव वसगो देहो योपि दैव वसगो खलु कर्म यावत् स्वारंभकं प्रति समीक्षतो एवो स्वासु तं सप्रपंचमधिरूढ समाधि योगः स्वाप्नं पुनर्न भजति प्रतिबुद्ध वस्तुः यथा पुत्राच्च वित्राच्च पृथग्मर्थो प्रतीयते अप्यात्मत्तेन अभिमता देहादेहे पुरुषस्तथा यथोल्मुकाद् विस्फुलिंगाद् धूमाद्वापि स्वसंभवात् अप्यात्मत्तेनाभिमताद् यथाग्निः पृथक् पुल्लुकात् भूतेन्द्रियान्तःकरणाद् प्रधाना जीवसंहितात् आत्मा तथा पृथक् द्रष्टा भगवान् ब्रह्मसंहितः सर्वभूतेषु चात्मनम् सर्वभूतानि चात्मनि इक्षेतानन्न भावेन भूतेषु इहो जदात्मतां सयोनिषु यथा योति सयोनिषु यथा ज्योतिरेकं नना प्रतीयते जोनीनां गुणो वैषम्याद् तथात्मा प्रकृतौ स्थितः तस्मादिमां स्वां प्रकृतिं दैवीं सदसदात्मिकं दुर्विभाव्यं पराभाव्यो स्वरूपेणावतिष्ठते इति श्रीमद्भागवत महापुराण प्रवंसं संहितायां वैयासिक्यां तृतीयस्कन्धे कपिलेये साधनानुष्ठानं नाम अष्टाविंशोऽध्यायः समाप्तः अथो श्रीमद्भागवत महापुराण प्रवंसं संहितायां वैयासिक्यां तृतीयस्कन्धे एकोनत्रिंशदोऽध्यायः प्रारम्भः श्रीदेवहतिरुवाच लक्षणं महदादीनां प्रकृतिः पुरुषस्य च स्वरूपं लक्षते अमीषां येन तत् पारमार्थिकं यथा संख्येषु कथितं जन्मूलं तत् प्रचक्षते भक्तियोगस्य मे मार्गं ब्रूहि विस्तरतः प्रभु विरागो येन पुरुषो भगवान् सर्वतो भवेत् आचक्षो जीवलोकस्य विविधा मम संस्कृतिः कालस्येश्वररूपस्य परेशाञ्च परस्यति स्वरूपं वतु कुर्वन्ति ध्यातोः कुशलं जनाः लोकस्य मिथ्याभिमतेरचक्षुषश्चिरं प्रसुप्तस्य तमसि अनाश्रये लोकस्य मिथ्याभिमतेरचक्षुषश्चिरं प्रसुप्तस्य तमसि अनाश्रये तमस्य अनाश्रये शान्तस्य कर्मसु अनुविद्धया धिया तमाविरासिः किलो योगवास्करः से मैत्री उवाचो इति मातुर्वचोः स्नक्ष्णं प्रतिनन्दो महामुनिः आबुभासे कुरुश्रेष्ठो प्रीतः स्त्वं करुणार्दितः श्री भगवान् वाच भक्तियोगो बहुविधो मार्गैर्भामिनी भावते श्री भगवान् वाच भक्तियोगो बहुविधो मार्गैर्भामिनी भावते स्वभावगुणमार्गेण पुंसां भावो विभिदति अभिसन्धायोजो हिंसां दम्भम् आश्चर्यमेव वा संग्रामभि भिन्न दृग्भावं मयि कुर्यात् स तमसः विषयान् अभिसन्धायो यशो मैसर्जमेव वा अर्चादौ अर्चयेद् जो मां पृथग्भावः स राजसः कर्मोन्निहारमुद्दिश्य परस्मिन् वा तदर्पणम् जजेद् जष्टव्यम् इति वा पृथग्भावः सात्त्विकः
मद्गुण श्रुतिमात्रेण मयि सर्वगुहाशयि मनोगतिरविच्छिन्ना यथा गंगाम्बसुअम् वधु लक्षणं भक्तियोगस्य निर्गुणस्य उदाहृतम् अहितुक्त्वा व्यवहृता या भक्तिः पुरुषोत्तमे शालोक्यशास्त्रीर्सामीप्यौ सारूप्यैकत्वम् अपि उत दीयमानं न गृह्णन्ति विना मत्सेवनं जनः स एव भक्तियोगाख्यो आत्तान्तिक उदाहृतः जेनाति ब्रजो त्रिगुणं मद्भावायोपपद्धते निषेवितानिमित्तेन सधर्मेण महीयसा क्रियायोगेन सस्तेन नातिहिंसे हिंस्रेण नित्यशः मध्यिष्णदर्शनस्पर्शो पूयास्त स्तुति अभिवंदने मध्यिष्णदर्शनस्पर्शो पूजा स्तुति अभिवंदने भूतेषु मद्भावनया सत्येन असंगमेन च महतां बहुमानेन दिनानां अनुकंपया मैत्रा चैवात्मतुल्येषु जमेन नियमेन च आध्यात्मिकानो श्रवणात् नाम संकीर्तनाच्च मे आर्जवेनार्जो संघेन निरहंक्रियाया तथा मद्धर्मणो गुणैरेतै परिसंशुद्धो आशयोः पुरुषस्वाञ्जसा भेति श्रुतमात्रो गुणं हिमां यथा वातुरथो घ्राणम् आवृङ्क्त्वे गन्धो आशयात् एवं योगो रतम चेतो आत्मनम अविकारीयत् अहम् सर्वेषु भूतेषु भूतात्मा अवस्थितः सदा तमवग्गायो मां मत्तो कुरुते अर्चा विरम्बनम् जो मां सर्वेषु भूतेषु संतमात्मनम् ईश्वरम् हित्वार्चम् भजते मौद्रात् भस्मनी एव जुहोति स दिशतः परकाये मां मानिनो भिन्नदर्शिनः भूतेषु बद्धवैरस्य न मनः शान्तिमिच्छति अहम् उच्चावचैर्द्रव्यैः क्रियोत्पन्नया नघे अहम् उच्चावचैर्द्रव्यैः क्रियोत् पन्नयानघे नैव तुष्येह नैव तुष्येह अर्चितो अर्चयाम भूतग्राम अवमानिनः ग्रामावमानिनः भूतग्रामावमानिनः अर्चादौ अर्चयेतावत् ईश्वरं मां सकर्मकृत् जावन्न वेदो स्वहृदि सर्वभूतेषु अवस्थितम् आत्मनश्च परस्वापि यः करोति अन्तरोदरं तस्यो भिन्नदृशो मृत्युर्विदधे भयमुल्बनम् अथो मां सर्वभूतेषु भूतात्मनं कृतालयम् अर्हे अर्हेत् दानमानाभ्यां मैत्राभिन्नेन चक्षुषा जीवः श्रेष्ठा हि अजीवानं ततो प्राणोभृतं शुभे ततः सचित्त्या प्रवरास्ततश्चेन्द्रियो वृत्तयोः तत्रापि स्पर्शो वेदिभ्यो प्रवरा रसो वेदिनः तेभ्यो गंधो विदः श्रेष्ठः ततो शब्दो वीदो वरः रूपभेदो विदः ततो ततश्च उभयतो रूपभेदो विदः ततो ततश्च उभयतो दः तेषां बहुपदः श्रेष्ठाश्चतुष्पादस्ततो द्विपाद ततो वर्णाश्च चत्यारोहस्तेषां ब्राह्मण उत्तमः
ब्राह्मणेषोऽपि वेदज्ञो हि अर्थज्ञो अभ्यधिकस्ततः अर्थज्ञात् संशयश्चित्ता ततो श्रेयानो सधर्मकृत् मुक्तसंगोस्ततो भूयात् दुग्ध्याधर्ममात्मनः तस्माद् मर्यार्पिता शेष क्रियार्थार्था निरन्तरः तस्माद् मर्यार्पिता शेष क्रियार्थात्मा निरन्तरः मय्यार्पितात्मनः पुंसो मयि संन्यस्तकर्मणः न पश्यामि परं भूतम् अकर्तुः समदर्शनात् मनस्वैतानि भूतानि प्रणमेत बहुमानयन् ईश्वरो जीवकलया प्रविष्टो भगवानीति भक्तियोगसो योगश्चो मया मानवी उदीरितः भक्तियोगस्यो योगस्य मया मानवी उदीरितः जयोरेकोत्तरेन्नैव पुरुषः पुरुषं व्रजेत् व्रजेत् एतद् भगवतो रूपं ब्रह्मणः परमात्मनः परं प्रधानपुरुषं दैवं कर्म विचेष्टितम् रूपो भेदास्पदं दिव्यं कालो इत्यभिधीयते भूतानां महदादीनं यतो भिन्नदृशां भयं यो अन्तः प्रविश्य भूतानि भूतैरत्याखिलाश्रयो स विष्णाख्ये अधियोग्य असौकालः कलयतां प्रभु न चास्य कश्चिद्वैतो न दिश्यो न च बान्धवः आविश्यत प्रमत्तोऽसौ प्रमत्तो जनमन्तकृत् यद्भयाद् बाति बातु अयं सूर्यहस्तपति यद्भयात् यद्भयाद् वर्षते देवो भगनो भाति यद्भयात् यद्वनस्पतयो भीता लताश्चौषधीविषहो शेषे काले अभिगृह्णन्ति पुष्पाणि च फलानि च स्रवन्ति सरितो भीता नोत्सर्पितु उदधीर्यतो स्रवन्ति सरितो भीता नोत्सर्पति उदधीर्यतो अग्निरिन्धे सगिरिभिर्भूर्न मज्जति मद्भयात् अदो ददाति शशतां पदं जन्यमात् नवः लोकं सदेहं तनुते महान् सप्तभिरावृतम् अदो ददाति शशतां पदं जन्यमात् नवहो लोकं सदेहं तनुते महान् सप्तभिरावृतं गुणाभिमानिनो देवः सर्गादिषु अशो यद्भयात् वर्तन्ते अनुयुगं तेषां वसो एतच्चराचरम् सो अनन्तो अन्तकरः कालो अनादिरादिकृत् अव्ययः जनं जनेन जनयन् मारयन् मृत्यूनान्तकम् सो अनन्तो अन्तकरः कालो अनादिरादिकृत् अव्ययः जनं जनेन जनयन् मारयन् मृत्यूनान्तकम् इति श्रीमद्भागवत महापुराणे परमहंसं संहितायां वैयासिक्यां तृतीयस्कन्धे कपिलेये भक्तियोगो नामैकोनत्रिंशोऽध्यायः समाप्तः अथो श्रीमद्भागवत महापुराणे परमहंसं संहितायां वैयासिक्यां तृतीयस्कन्धे त्रिंशदध्यायः प्रारम्भः श्रीभगवान् वाचो तस्यैतस्यो जनो नूनं नायं वेदो उरुविक्रमं काल्यमानोऽपि बोलेन वायुरिवो घनावलिः यं यम् अर्थम् उपादत्ते दुःखेण शोकहेतवे तं तं धुनोति भगवान् पुमान् शोचति यत्कृते
यत् अध्रुवस्य देहस्य शानुबन्धस्य दुर्मतिः ध्रुवानि मन्नते मोहाद् गृहक्षेत्रो वसूनि च जन्तुर्वैभव एतस्मिन् जां जां जोनिं मनोव्रजेत् तस्यां तस्यां स लभते निवृतिं न विरज्यते नरकस्थ योऽपि देहं वैना पुमांस्त्यक्तुमिच्छति नारकां नारक्यां निवृत्तौ सत्यां देवमया विमोहितः सत्सङ्गरहितो मर्तो वृद्धो सेवापोरिच्युतः माम् अनारद्धो दुःख्यार्तो कुटुम्बासक्तो मानसः आत्मो जया सुतागारो पशुद्रोविणबन्धुषु निरूढमूलहृदयो आत्मनं बहुमन्नति सदज्यमानो सर्वाङ्गो ईशाम् उद्वहनाधीना करोत्यविरतं मूढो दुरीतानि दुराशयो अक्षिप्तात्तेन्द्रियो अक्षिप्तात्तेन्द्रियो स्त्रीणाम् असतीनां च मायया रहो रोचितया लापै शिशुनं कलोभाषिणं गृहेषु कुटधर्मेषु दुःखोत्तन्त्रेषु अतन्त्रितः अतन्द्रितः कुर्वन् दुःखप्रतिकारं दुःखवत् मन्नते गृहे अर्थैरापादितैर्गुर्वाहिंसयेतः ततश्च तान् प्रश्नाति येषां पोषणे शेषभुक् जाति अध स्वयं वार्तया लुप्यमानायम् अरब्धया पुनः पुनः लोभाभिभूतो निःस्वत्वः परार्थे कुरुते स्पृहम् कुटुम्बभरणे अकल्यो मन्दो भाग्यो वृथोद्यमः श्रियाविहीनः कृपणोधायन् स्वास्वीतिमूढधि एवं सभरणाकलम् एवं सभरणाकल्यं तत्कलत्रादयस्तदा नाद्रियन्ते यथा पूर्वं कीनासा इवो गोरजम् तत्रापि अयातु निर्भेदो भ्रियमानः स्वयं भृत्वै जरयोपात्तो वैरूप्यो मरणाभिमुखो गृहे अस्ते अवमतोपोन्नस्तो गृहपालो इव अहरन् अस्ते अवमतो उपन्यस्तो गृहपालो इवाहरन् आमयाब्बो प्रदीप्ताग्निरल्पाहारो अल्पचेष्टितः अस्ते अवमतोपन्यस्तो अस्ते अवमत्तो अस्ते अवमत्तोपन्यस्तो गृहपालो इवाहरन् आमयाब्बो प्रदीप्ताग्निरल्पाहारो अल्पचेष्टितः वायुनो उत्क्रमतो द्वारो कोपो संमृद्धो नाडिना काशो शासो कृतायास कण्ठो घुर्घुरायति सयानो सयानो सयानः परिशोचद्भि सयानः परिशोचद्भिः परिवृतः स बन्धुभि वाच्यमानोऽपि न ब्रूते कालो पाशो वसंगतः एवं कुटुम्बभरणे व्यापृतात्मा अजितेन्द्रियः म्रियते रुदतां सानं उरुवेदनाया अस्तधि जमोदूतौ तदा प्राप्तौ भीमौ सर्वसेक्षणौ सदृष्ट्वा त्रस्तहृदयो सकृत्मूत्रं विमुञ्चति जातो न देहो आवृत्तो पाशैर्वध्या गले बलात् नयतो दीर्घं माध्यन्यं दण्ड्यं राजभटा यथा
तयोर निर्विन्न हृदय हृदय तज्जन तज्जन जातवे पथु पथि शीर भक्षमान आत्तो अघम समनुस्मरण खुत्तीट परितो अर्को दधानला निलय खुत्तीट परितो अर्को दधानना लिलोई खुत्तीट परितो अर्को दधानला नला निलोय संतप्पमानः पथि तप्त बालुके कृच्छेण पृष्ठे कसायाच तारितः चलति अशक्त योपि निराश्रमो निराश्रमोदके निराश्रमोदके तत्र तत्र पतन शांतो मूर्छितः पुनरुत्थितः पथा पापीयसा नीतः स्तमसा जोम साधनम् योजनानां सहस्राणि नवतिर्नव चाधन त्रिभिर्मुहूर्तेदाभ्यां वा नीतो प्राप्नोति यातनः आदिपनं स्वागात्रानं वेष्टयतु उल्मुकादिवि आदिपनं स्वगात्रानं वेष्टयत्तुल्लुकादिभिः आत्मोमांसादनं कापि सकिद्दत्तं परतो यपीवा जीवतः शान्तो भूर्भारं जीवतः शान्तो भूधारम् जीवतश्चान्ताभूधारम् जीवतश्चान्ताभूधारम् सगृहैर्जमसाधने सर्पो वृश्चिको दंशाद्वैर्दशद्भिश्चात्मवैशेषं कृन्ताञ्चावयवसो कृन्ताञ्चावयोवसो गजाधिभ्योऽभिदापनं पातनं पातनं गिरिशृङ्गेभ्यो पातनं गिरिसिंहेभ्यो पातनं गिरिसिंहेभ्यो पातनं गिरिसिंहेभ्यो रोदनञ्चाम्बुगर्तयो जास्तामिश्रान्दतामिश्रो रौरवाद्याश्चो यातनः भुङ्क्ते नरो वा नारी वा मिथो सङ्गेन निर्मितः अत्रैव नरकः सर्ग इति मातुः प्रचक्षते या जातुना वै नारकास्ता इहा योऽपि उपलक्षितः एवं कुटुम्बो बिभ्रानो उदरम्भरो एव वा विसृज्ये अहो भयं प्रेतो भुङ्क्ते तत्फलमीदृशम् एकः प्रपद्यते ध्वान्तं हितेह स्वं कलेवरं कुशलेतरो पाथेयो भूतद्रोहेण यद्भृतं दैवेन आसादितं तस्य समलं निरये पुमान् भुङ्क्ते कुटुम्बपोषणस्य दैवेन आसादितं तस्य समलं निरये पुमान् भुङ्क्ते कुटुम्बपोषस्य दैवेन आसादितं तस्य समलं निरये पुमान् भुङ्क्ते कुटुम्बपोषस्य हृतबी हितवित्तो इवातुरः केवलेन हि अधर्मेण कुटुम्बभरणः सुखः याति जीव अन्धतामिश्रं चरमं तमसः पदम् अधस्ताद् नरकलोकस्य यावतीर्यतनास्तुतः क्रमशः समनुक्रमो पुनरत्रा व्रजत्सुचिः अधस्ताद्लोकस्य यावतीर्जातनास्तुतः क्रमशः समनुक्रमो पुनरत्रा व्रजत्सुचिः इति श्रीमद्भागवत महापुराण परमहंसं संहितायां वैयासिक्यां तृतीयस्कन्धे कपिलेये धर्मो विपाको नाम त्रिंशोऽध्यायः समाप्तः। अथो श्रीमद्भागवत महापुराण परमहंसं संहितायां वैयासिक्यां तृतीयस्कन्धे एकत्रिंशोऽध्यायो प्रारम्भः। श्री भगवान् वाचो
कर्मणा दैवे दैव नेत्रेण जन्तोर्देहोपपत्त्वये स्त्रियः प्रविष्ट उदरं पुंसो रेतो कनाश्रयोः कललन्ति कुरात्रेण पञ्चरात्रेण बुद्बुदं दशार्हेण तु कर्कन्दूपिषण्डो वा ततो परं मषेण तु शिरोदाभ्यां बाहवाङ्घ्राद्यङ्गविग्रहो नखो रोमास्थि मर्माणि लिङ्गो छिद्रोद्भव स्त्रिभिः चतुर्भिर्भावतो सप्तो पञ्चभिः कुत्तीळोद्भवः षडोभिर्जरायूणावितः कुक्षौ भ्रमति दक्षिणे मातुर्जग्धान्नोपानाद्वैरेधो रेधोध्यातु रसन्मते शेते बिन्मूत्रयोर्गते स जन्तुर्जन्तुसंभवे कृमिभिः खतु सर्वाङ्गः शौकुमार्यात् प्रतिक्षणम् कृमिभिः खतु सर्वाङ्गः शौकुमार्यात् प्रतिक्षणम् मूर्छमाप्नोति मूर्छामाप्नोति उरुक्लेशस्तत्रो तत्रैक्षुधितैमहु मूर्छाप्नोति रुरुक्लेशस्तत्र त्वयि खुदितोयि मुः कटु तीक्ष्णोष्णो लवणो खाराम्लादि विरुल्भनै मातृभुक्तैरुपस्पृष्टः सर्वाङ्गोत्थितवेदनः उल्बेन संवृतस्तस्मिन् अस्त्रैश्च बहिरावृतः अस्ते कृत्वा शिरः कुक्षौ भुग्नो पृष्ठो शिरोधरः अकल्यः साङ्गो चेष्टायां शकुन्त इव पञ्जरे तत्रो लब्ध श्रुतिर्दैवाद् कर्म जन्म सतद्भवं स्मरन् दीर्घो मनुच्छासं शर्मो किं नाम विन्दति आरभ्यो सप्तमासाद् लब्धो बोधोऽपि वेपितः नैकत्रास्ते श्रुतिवातैर्विष्ठा भूरिव सोदर नाधो मानो ऋषिर्भीतः सप्तवद्भिः कृताञ्जलिः स्तुवीत त्वद्विक्लवया वाचा येन दरिः अर्पितः सजीववाच तस्योपसंयमवीतुं जगदिच्छयात्तो ननातोनोर्भुवि चलच्चरणारविन्दं सोऽहं व्रजामि शरणं हि अकुतो भयं मे जेनेदृशगतिरदश्य अदश्य शतो अनुरूपा जस्तु अत्रो बद्ध इव कर्मभिरापृतात्मा भूतेन्द्रियाशयो मयि मबलम्ब मायाम् अस्ते विशुद्ध्यम् अविकारमखण्डबोध मा तप्पमानहृदये अवसीतं नमामि जः पञ्चभूतो रचिते रहितः शरीरे छन्नो अजथेन्द्रियो गुणार्थो चिदात्मको अहम् तेनाविकुण्ठमहिमानं ऋषिं तमीणं वन्दे परमं प्रकृतिपुरुषोयो पुंसां यः पञ्चोभूतरचिते रहितः शरीरे छन्नो अजथेन्द्रियगुणार्थो चिदात्मको अहं तेनाविकुण्ठमहिमानं ऋषिं तमीणं वन्दे परम् प्रकृतिपुरुषयो पुमांसं जन्मायया उरुगुणकर्मा निबन्धनेनास्मिन् जन्मायजो उरुगुणकर्मा निबन्धनेनास्मिन् संसारिके पथि चरं स्तदतिश्रमेण नष्टश्रुतिः पुनोरयं प्रवृणीतलोकम् युक्त्या कया महदनुग्रहमन्तरेण
ज्ञानम यदि तदधाद कतम स देवस्त्रैकालिकं स्थिरश्चरीषु अनुवर्तितास् संशम ज्ञानम यदि तदधाद कतम स देवस्त्रैकालिकं स्थिरचरीषु अनुवर्तितांशम् त्वं जीवकर्म पदवीम् अनुवर्तमानः स्तापत्रयोपशमनाय वयं भजेम देहा देही अन्न देह विवरे देह्यान्न देह विवरे देह्यान्न देह विवरे जठराग्निनाश्रिग्भिन्मूत्रकूपपतितो भृशतप्त देह इच्छन्नीतो विवसितुम् इच्छन्नीतो विवसितुम् गणयन् समासानो निर्वसति कृपणो धीर भगवान् कदानु जेने दृशं गतिमसो दशमास ईशो संग्राहीतः पुरुदयेन भवादृशेण सेनैव तुष्योतु सेनैव तुष्योत्कृतेन सद्दीननाथः को नाम तत्प्रति विनाञ्जलिमस्य कुर्यात् पश्यतायां धीषणया ननु सप्तभद्री शरीरके दमो शरीरार्जपरः सदेहे पश्यतया धीषणया ननु सप्तभद्री शरीरके दमो शरीरज परः स देहे यत् सृष्टयास यत् सृष्टयास तमहं पुरुषं यत् सृष्टयास तमहं पुरुषं पुराणं पश्ये बहिर्हृदि च चैत्तमीव प्रतीतं यत् सृष्टयास तमहं पुरुषं पुराणं पश्ये बहिर्हृदि च चैत्तमीव प्रतीतं स्वाहं वसन् ओपि विभो सो अहं वसन्नोपि विभो बहु दुःखवासं गर्भात् न निर्जिगमिष्ये बहिरन्धकूपे यत्रोपयातमुपसर्पति देवमाया मिथ्यामतीर्जदनु संसृतिश्चक्रमेतत् तस्मादहं विगतविक्लवो उद्धरिष्ये आत्मनम् आसु तमसः सुहृदात्मनैव भूयो यथा व्यासनम् एतद् अनेकरन्ध्यं मामे भविष्यत् उपोषादितो विष्णुपादः श्री भगवान् वाचो एवं कृतमतीर्गर्भे दशमास्योस्तु वत् ऋषिः सद्यो क्षिपत्वार्वाचिन् प्रसूतैर्सुतिमारुतः तेनावशिष्टः सहसा कृत्वा वाक्शीरो आतुरः विनिष्क्रामति कृच्छेन निरुच्छासो हतश्रुतिः पतितो भुवस्रिक् मिश्रो विष्ठा भूरिव चिष्ठते रुरुयोति गतिज्ञाने विपरीतां गतिं गतः परश्छन्दम् अभिदूषा पुष्यमानो जनेन स अनभिप्रेतमापन्यः प्रत्याख्यातो मनीश्वरः शायितो सुअसूचि पर्यङ्के तेनावशिष्टः सहसा कृत्वा वाक्शीर आतुरः विनिष्क्रमोत्कृच्छेन निरुच्छासो हतश्रुतिः पतितो भुव्योस् श्रृङ्मिश्रो विष्ठा भूरिव चिष्ठते पतितो भुव्योस्रिक्
मिश्रो विष्टा भूरी वचिष्ठति रोरुयति गति ज्ञान विपोरितां गतिं गतः परोश्चन्द्यम् अभिदूषा पुष्यमानो जनेन सा अनभिप्रेतमापन्यः प्रत्यख्यातुं मनीश्वरः शयितो असुचि पर्यांके यन्तुः सेदयो दूषिते नेशः कुण्डयने अंगनाम आशासनो उत्थान चिष्टते चिष्टने तुदन्त्यमतचं दंशामसकामत्कुनादयोः रुदन्त्यं गतो ज्ञानं क्रमयोः कृमिकं यथा इति एवं शैशवं भुङ्क्ता इत्येवं शैशवं भुक्त्वा इत्येवं शैशवं भुङ्क्त्वा दुःखं पौगण्डमेव च अलब्ध्याभीप्सितो अज्ञानादिग्धो मन्युः सुचार्पितः सहो देहेन मानेन बद्धो मा वर्धमानेन मन्युना करोति विग्रहं कामी कामिषु अन्ताय चात्मनः भूत्वै पञ्चभिरारब्धे देहि अबुद्धो असकृत् भूतोई पंचभीरारब्धे देहे देह्या देहि अभूद असकृत अहम ममेति असद्ग्राहो करोति कुमतिर्मतिम तदर्थम कुरुते कर्म यद्बद्धो याति जद्बद्धो याति संस्कृतिम तदर्थात् कुरुते कर्म जदबद्धो याति संस्कृतिम जो अनुयाति ददत् क्लेशम अविद्वा कर्म बंधनः यद्यासद्भि पति पुनः श्रीष्णो दरो कृतोद्दमै अस्थित रमते यन्तुः स्तमो विशति पूर्ववत् सत्यं शौचं दया मौनं बुद्धिर्हि श्रीर्जशोः क्षमा समोदमो भगश्चेति यत् संज्ञात् याति संशयम् तेषु अशान्तेषु मूढेषु खण्डितात्मोषु असाधुषु संयम न कुर्यात् सच्चेषु यसित् क्रीडामिगेषु च न तथा भवेद् बन्धो न तथा भवेद् मोहो न तथा भवेद् मोहो न तथा भवेद् बन्धो बन्धश्चान्न प्रसङ्गतः यसित् संज्ञाद् यथा पुंसो यथा तत्सङ्गि संगतः प्रजापतिः स्वां दुहितरं दृष्ट्वा तद्रूपभद्धर्षितः रोहित भूतां सोन्न धावत दृश्य रूपी अतत अतप हतपत प्रजापति ही स्वांगदुहितरम दृष्ट्वा तद्रूप दर्शितः रोहित भूतां सोन्न धावत दृश्याद रूपी हतत त्रपः सत्सृष्टो सृष्ट सृष्टेषु तत्सृष्टो सृष्टेषु को नु अखण्डितधीपमान ऋषिं नारायणं मृते यसेदमयेव मायया मय्येहो मायया बलं मे पश्यो मायया स्त्रीमर्यायिनो दिशं बलं मे पश्यो मायया स्त्रीमर्यामयिनो दिशं जा करोति पदा क्रान्तानो भ्रूविज्जिम्बिन केवलं संज्ञं न कुर्यात् प्रमोदासु यातु योगस्य पारं परमारुरुक्षु
सत्सेवया प्रतिलब्धात्मलाभ वदन्ति या निरयद्धारमस्य जोपो याति सनैर्माया योपो याति सनैर्माया यशित देवो विनिर्मिता ताम इक्षतात्मनो मृत्युम त्रिनैर्कूपमिवावृतम् योपो याति सनैर्माया योषित देव विनिर्मिता तमिक्षेतात्मनो मृत्युम त्रिनैर्कूपमिवावृतम् जामन्नते पतिम् मुहादम् जांग मन्नते पतिम् मुहाद मत्मायां मृषभायतिम् स्त्रित्वं स्त्रीसंगतः प्राप्तो वित्तापत्तो गृहो प्रदम् तम आत्मनो बिजानीयाद तपत्तपत्तो गृहात्मकम् तम आत्मनो बिजानीयात् पत्तपत्तो गृहात्मकम् दैवो पोषादितम् मृत्युम् मृगयोर्गायनम् यथा देहेन जीवभूतेन लोको लोकात् मनोव्रजन् देहेन जीवभूतेन लोकात् लोकमनोव्रजन् भुञ्जान एव कर्माणि करत्वाभिरतं पुमान जीवो हि अस्यानुगो देहो भूतेन्द्रियो मनोमयो तन्निरोधो अस्यो मरणो माभिर्भावस्तु संभवः द्रव्योपलब्धिस्थानस्यो द्रव्यक्षायोग्यता यथा जदा द्रव्योपलब्धिस्थानस्यो द्रव्यक्षायोग्यता यदा तत्पञ्चत्यं महत् मानाद् उत्पत्तिर्द्रव्यदर्शनम् यथाक्नोर्द्रव्योवयोबो दर्शनायोग्यता यदा तदैव चक्षुषो द्रष्टित्वायोग्यतानयो तस्मात् न कार्यो संत्रासो न कार्पण्यम न संभ्रमः बुद्ध्या जीवगतिम धीरो मुक्त संगो चरेत्यो सम्यक् दर्शनया बुद्ध्या योगो वैराग्ययुक्तया माया विरोचिते लोके चरेत्ना शोकलेवरम् इति श्रीमद्भागवत जी महापुराणे परमहंस संहितायां वैयासक्तम तृतीय स्कंदे कपिलेय जीवगोतिर्नामैकोत्रिंशोऽध्यायो समाप्तः अथो श्रीमद्भागवत जी महापुराणे परमहंस संहितायां वैयासक्तम तृतीय स्कंदे द्वात्रिंशदध्यायो प्रारंभ श्री भगवान वाचो अथो जो गृहो मेधियानो धर्मानेवासनो गृहे कामं अर्थञ्चो धर्मानुसानो दुग्धि भुयोः पिपर्तितानो स चापि भगवद्धर्मात् काममूरो परान्मुखो जजति क्रोतुभिर्देवानो पितृंश्च श्रद्धयान्वितः तत्श्रद्धया क्रान्तमतिः पितृदेवव्रतः पुमानो गत्वा चांद्रमसं लोकं सोमपा पुनरेशति जदा चाहिन्द्रो सय्यायं सेते अनन्तासनो हरिः तदा लोकालयं यान्ति एते गृहमेधिनां जेषधर्मं न दुह्यन्ति धीरः कामार्थे तवे निःसंज्ञान्यस्तो कर्मणः प्रशान्तः शुद्धचेतसः
निवृत्ति निवृत्ति धर्म नितरान निवृत्ति धर्म निरता निवृत्ति धर्म निरता निर्ममा निरहंकृता सधर्मात्तेन सत्येन परिशुद्धेन चेतसा सूर्य सूर्योद्बारेण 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 इत्ते यान्ति पुरुषं विश्वतो मुखं परावरीशं प्रकृतिम् अशोत्पत्ति अन्तो भावनम् दीपरार्धावसाने प्रलयो ब्रह्मणस्तुते तावद् अध्यासते लोकं परस्सो परिचिन्तकः खाम्बो खाम् खा अम्बो अनला नीलो खाम्बो अनला नीलो वियत् मनो इन्द्रियार्थो भूता दिविः परिवृतं परि संजहिर्षु अव्याकृतं विशति जर्हि गुणत्रयात्मा कालं पराक्षं मनोभूयो परहो स्वयंभु एवं परित्यो भगवन्तं मनुप्रविष्टा ये योगिनो जीतं मरुद्मनसो विरागः तेनैव साकम् अमृतं पुरुषं पुराणं ब्रह्म प्रधानम् उपयान्ति अगताभिमाना अथो तत्सर्वभूतानां हृत्पद्मेषु कृतालयं श्रुतानुभावं शरणं व्रजो भवेन भामिनि आद्यः स्थिरोचराणां यो वेदगर्वो सहर्षिभिः योगेश्वरैः कुमाराद्वैः सिद्धैर्योगप्रवर्तकैः भेदो दृष्ट्वाभिमानेन निःसङ्गेनापि कर्मणा कर्तृत्वात् सगुणं ब्रह्म पुरुषं पुरुषर्षभं स संसृत्य पुनः काले कालेन ईश्वरमूर्तिना जाते गुणो व्यतिकरी यथा पूर्वं प्रजायते ऐश्वर्यपारमेष्टञ्च तेऽपि कर्म विनिर्मितं निषेव्यो पुनरायन्ति गुणो व्यतिकरी सति जेतु इहा शक्त मनसो जेतु इहा शक्त मनसो कर्मसु शुद्रय शुद्धयान्वितः कुर्वन्ति अप्रतिसिद्ध्यानि नित्यान्यपि च तत्कृष्ण तत् कृष्णसः जेतु इहा शक्त मनसः जेतु इहा शक्त मनसः कर्मसु श्रद्धयान्वितः कुर्वन्ति अप्रतिसिद्ध्यानि नित्यानि ओपि च कृष्णसः रजसा कुण्ठमनसः कामात्मानो अजितेन्द्रियः पितॄण यजन्ति अनुदिनं गृहेषु अभिरताशयः त्वैर्वर्गिकास्ते पुरुषा विमुखा हरिमेधस कथायां कथनीय उरुविक्रमस्य मदोद्दिशः नूनं दैवेन विहता ये चाच्युतो कथासुधां हित्वा शृण्वन्ति अशदगाथः पुरीशमीव बीडभूयः दक्षिणेन पथार्यान्त दक्षिणेन पथार्याम्न दक्षिणेन पथार्याम्न पितृलोकं व्रजन्ति ते प्रजामनु प्रजायन्ते शमशानन्तक्रियाकृतः दक्षिणेन पथार्याम्न पितृलोकं व्रजन्ति ते प्रजामनु प्रजायन्ते शमशानाक्रान्तक्रियाकृतः ततस्ते खीण सुकृतः पुनर्लोकमिमां प्रति पतन्ति विवसा देवै सद्यो विभ्रंशितोदयः तस्मात् त्वं सर्वभावेन भजस्व परमेष्ठिनं तद्गुणाश्रयाया भक्त्या भजनीयपादपदाम्बुजम्
वासुदेव भगवति भक्ति योग प्रयोजितः जनयत्वासु वैराग्यं ज्ञानं यत् ब्रह्मदर्शनम् जदाशोचित्तमर्थेषु समेषु इन्द्रियवृत्तिभिः न विगृह्णाति वैषम्यं प्रियम् अप्रियाम् इति उतो प्रियम् अप्रियाम् इति उतो स तदैवात्मोनात्मनं निःसंज्ञं समदर्शनं हेयोपादेयोरहितमारूढं पदमिक्षते स तदैवात्मनात्मनं निःसंज्ञं समदर्शनं हेयोपादेयोरहितमारूढं पदमिक्षते ज्ञानमात्रं परं ब्रह्म परमात्मेश्वरोपमानो दृश्वादिभिः पृथग् भावैर्भगवानेक ईहते एतावनेव योगेन समग्रेणेह योगिनः एतावनेव योगेन समग्रेणेह योगिनः युज्यते अभिमतो ह्यार्थ यद् असङ्गस्तु कृष्णसः ज्ञानमेकं प्राचीनैरिन्द्रियैर्वन्यगुणम् अवोभाति अर्थरूपेण भ्रान्त्या शब्दादिधर्मणा यथा महानहं रूपो स्त्रीविद् पञ्चविधः स्वराटो यथा महानहं रूपो स्त्रीविद् पञ्चविधः स्वराटो एकादशो विधस्तत्रो वपुरण्डं जगद्यतः एतद्वै श्रद्धया भक्त्या योगाभ्यासेन नित्यशः समाहितात्मा निःसंज्ञो विरक्तः परिपश्यति एतद्वै श्रद्धया भक्त्या योगाभ्यासेन नित्यशः समाहितात्मनिःसङ्गो विरक्तः परिपश्यति इति एतत् कथितं गुरुविज्ञानं तद् ब्रह्मदर्शनं जेनावबुद्धते तत्त्वं प्रकृतिः पुरुषस्य च ज्ञानयोगश्च मन्निष्ठो निर्गुण्यो भक्तिलक्षणः दयोरपि एक एवार्थो भगवत्शब्दलक्षणः ज्ञानो योगश्च मन्निष्ठो नैर्गुण्यो भक्तिलक्षणः द्वयोरपि एक एवार्थो भगवत्शब्दलक्षणः जथेन्द्रियै पृथग् दारैरर्थो बहुगुणाश्रयो एको नानीयते तद्भगवद् जथेन्द्रियैर्पृथग्दारैरर्थो बहुगुणाश्रयो एको नानीयते तद्वद् भगवान् शास्त्रोवत्मभिः क्रियया कृतभिर्दानै तपः श्रद्धायोमर्शनै आत्मेन्द्रियो येनापि संन्यासेन च कर्मणां योगेन विविधाङ्गेण भक्तियोगेण चैव हि योगेन विविधाङ्गेण भक्तियोगेण चैव हि धर्मेण उभयचिह्नेन ज प्रवृत्तिनिवृत्तिमान् आत्मतत्त्वावबोधेन वैराग्येण दृढेन च इयते भगवानेभि सगुणो निर्गुणः सदृक् प्रवोचं भक्तियोगस्वस्वरूपं ते चतुर्विधं
कालस्य चाव्यक्तगतिर्यन्तर्धावति यन्तुषु जीवस्य संस्कृतिर्बहुवीरविद्याकर्मनिर्मिता जीवस्य संस्कृतिर्बहुवीरविद्याकर्मनिर्मिता ज्यासु अंगो प्रविशन् आत्मा न वेदो गतिमात्मनः नैतद् खलायो उपदिशेत् नाभिनीतायो कर्हिचित् न स्तब्धायो न भिन्नायो नैव धर्मधयाय च न ललुपायो उपदिशेत् न गृहाढूरचेतसे न भक्तायो चौमे यातु न मद्भक्तो विद् मद्भक्तो दिशामपि श्रद्धाधानायो भक्तायो विनीतायनसूयभि भूतेषु कृतमैत्रायो शुश्रूषयाभिरताय च बहिर्जातो विरागायो शान्तचित्तायो दीयते निर्मात्सरायो शुचये यस्याहं प्रियसां प्रियः य इदं शृणुयाद् ज इदं शृणुयाद् अम्ब श्रद्धया पुरुषः सकृत् जो बाभिभद्वा जो बाभिधत्वे मच्चित्यो शह्येति पदविंचमे इति श्रीमद्भागवते महापुराणे परमहंसां संहितायां वैयासिकां तृतीयस्कन्धे कपिलेये कर्मो विपाको नाम द्वात्रिंशोऽध्यायः समाप्तः। अतो श्रीमद्भागवते महापुराणे परमहंसासंहितायां वैयासिकां तृतीयस्कन्धे त्रयोत्रिंशोऽध्यायः प्रारंभः। श्री मैत्रो वाच एवं निशम्म कपिलस्य वचो जनित्री साकार्दमस्य दयिता किलो देवहूतिः विश्रस्तमोह पटलात् तमभि प्रणम्य तुष्टाव तत्त्व विषयांकित सिद्धि भूमिम्। श्री देवाहूतिर्वाच अथापि अजो अन्तः सलीले शयानं भूतेन्द्रियार्थात्ममयं वपुस्ते गुणप्रवाहं सदशेषबीजं दद्धौ स्वयं जज्जठराब्जजातः स एव विश्वस्य भवान् विधत्ते गुणप्रवाहेण विभक्तवीर्यः सर्गाद्दानी हो अभी तथा भीषण दिरात्मेश्वरो अतर्क सहस्र शक्ति ही सत्वं भृतो मे जठरेन नाथो कथम नु जस्यो जस्योदरो एतदासित विश्वं जुगान्ते बटपत्र एकः शेते स्म मया शिशुरंघ्रिपानः त्वं देहतंत्रो प्रशोमायो पापमनां निर्देशो भायांच विभो विभूतये यथावतारस्तवो सुकरादयोस्तथायं कोऽपि आत्मपथोपलब्धये यथावतारस्तवो सुकरादयोस्तथायं अप्यापि आत्मपथोपलब्धये जन्यामधेयो श्रवणानुकीर्तनात् यत् प्रहवनाद् यत् स्मरणादपि कचित् शद ऊपि शद्दहो शवनाय कल्पते कुतः पुनस्ते भगवन् भगवन्नुदर्शनात् अहोबतु सपचो त्वतो गरियान् अहोबतु सपचो अतो गरियान् यज्जिह्वाग्रे वर्तते नामतोभ्याम् ते पुहुस्तपस्ते जुहुभु सुष्णुराध्या ब्रह्म्यान उचुर्नाम गृणन्ति जेहते त्वम् अहम् ब्रह्म परम पुमांसं प्रत्यक्षोतस्यात्मनि संविभाव्यम् त्वाम् अहम् ब्रह्म परम पुमांसं प्रत्यक्षतस्वात्मनि संविभाव्यम् सतेजसाधस्तगुणप्रवाहं वन्दे विष्णुं कपिलं वेदगर्वं। श्रीमैत्रोवाचो
ईडितो भगवान एव कपिलाक्षः परम पुमान वाचा विक्लवयित्वा वयित्वा हो मातरम मातृवत्सलः श्री मैत्रुवाचो ईडितो श्री मैत्रुवाचो ईडितो भगवान एवं कपिलाक्षं परम पुमान वाचा विक्लवयित्वा हो मातरम मातृवात्सलः भगवान वाचो मार्गेण अनेन मातस्ते सुसेव्येन उदितेन मे अस्थितेन परम काष्ठाम अचिराद अवरोत्ससि श्रद्ध्यत्स्वैतद्मतं मह्यं जुष्टं जद् ब्रह्मवादिभिः जेनो माम अभयं जाय मृत्युं इच्छन्ति अतद्विदः श्रीमत्रुवाचो इति पदर्शो भगवान उशतीमात्मनोगतिं श्रीमत्रुवाचो इति पदर्शो भगवान उशतीम आत्मनोगतिम स्वमात्रा ब्रह्मवादिन्या कपिलो अनुमतो जजौ सा चापि तनयोक्तेन योगादे योगादेशेन योगजुक् तस्मिन् आश्रमो आपीडे सरस्वत्या समाहिता अभिक्नावो गाहो कपीशानो जटिलानो कुटिला लोकानो आत्मानंचो उग्र तपसा बिभ्रति चिरीनं कृतं प्रजापतिहे कर्दमस्यो तपो योगो विज्यम्भितम् सगार्हस्थो मनुपम्यम् सगार्हस्थ्यम् अनुपम्यम् पार्थं वैमानिकैरपि प्रजापतिः कर्दमस्यो तयो तपो योगविज्यम्भितम् सगार्हस्थो मनुपम्यम् पार्थं वैमानिकैरपि पयो फेण निवाह सय्या दान्त्या रुक्मो परिच्छदः आसनानि च हैमानि सुस्पर्शास्तरननानि च सच्छो स्फटिक कुड्डेषु महामारकतेषु च रत्नो रत्नो प्रदीपा आभान्ति ललना रत्न संयुतः गृहोद्दानो कुसुमय कुसुमितै गृहोद्दानं कुसुमितै रम्यं बहवामरद्रुमै कुजद्विहङ्गो मिथुनं गायदमत्तमधुव्रतं यत्रो प्रविष्ट्वात्मनं विबुधानुचराज्ञुः व्याप्यामुत्पलगन्धिन्यां कर्दमेन उपलालितं हित्वा तदीप्सीततमं ओपी अखण्डलो योषितां हित्वा तदीप्सीततमं ओपी अखण्डलो योषितां किञ्चिच्चकारवदनं पुत्रो विश्लेषणातुरा वनं प्रवज्जीते पत्तु अपत्तविरहातुरा ज्ञातो तत्यापि अभूत् नष्टे वत्से गौरीववत्सला तमेव धायति देवं अपत्यं कपिलं हरिं बभूवाचीरतो वत्स निःस्पृहा तादृशे गृहे धायति भगवद्रूपं जदाहो ध्यानगोचरं सूतः प्रसन्नवदनं
समस्तव्यस्त चिंतया धायति भगवद रूपं जदाहो ध्यानगोचरं सुतः प्रसन्न वदनं समस्त व्यस्तो चिंतया भक्ति प्रवाह योगेन वैराग्येन बलीयसा युक्तानुष्ठान जातेन ज्ञानेन ब्रह्महेतुना विशुद्धेन यदात्मनम आत्मना विशतो मुखम स्वानु भूत्वा तिरोभूतो माया गुणो विशेषणम् ब्रह्मण्यवस्थितमतीर भगवती आत्मो संश्रये निवृत्त जीवापत्तित्वात् धीनो क्लेशाप्त निवृत्ति नित्यारूढो समाधित्वात् परावृत्त गुणो भ्रमा न सस्मारो तदात्मनं सपने दृष्टो मिवोत्थितः तद्देहो परतो पोषो ओपि क्रीशश्चाद्धो संभवात् तद्देहो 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 तद् तद्देहो परतो पो तद्देहो परतो पोषो ओपि अक्रीशश्चाद्धो संभवात् तद्देहो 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 परतः तद्देहो परतो पोषो ओपि अक्रीशो चाद्धो संभवात् तद्देहो परतो पोषो ओपि अक्रीशश्चाद्धो संभवात् बभू मलैरवच्छन्यः स धूम इवो पावकः सांग्यं तपोयोगमयं मुक्तो केशं गतांबरं दैनो गुप्तं न बुबुधे वासुदेव प्रविष्टधि एवं सा कोपिलोक्तेन मार्गेन आचीरतः परम् आत्मनं ब्रह्म निर्वाणं भगवन्तं तमापः जदा विरासीत् पुण्यतमं क्षेत्रं त्रैलोक्यविश्रुतं नाम्ना सिद्धपदं यत्रोषा संसिद्धिम् उपेयुषि तस्याहास्तद्योगो विधूतो मार्तं मर्तम् अभूत् सरित् स्वतस्वाङ्पवरा सौम्यो सिद्धिदा सिद्धसेविता कपिलेयोऽपि महायोगी भगवान् पितुराश्रमात् मातरं समनुज्ञाप्यो प्राग्गुदीचिं दिशं जजौ सिद्धो चरणो गन्धर्वैर्मुनिभिश्चाप्सरो गणैः स्तूयमानः समुद्रेण दत्यार्हणो निकेतनः अस्ते योगं समास्थायो संख्याचार्यैरविष्टुतः त्रयानाम ओपि त्रयानाम ओपि लोकानाम मुपो शांतै समाहितः एतद् निगदितं दातु यत् पृष्टो अहम् तवानघ कपिलस्य च संवादो देवहूतेश्च पावनः य इदं मनुश्रृणोति जो अभिधत्वे कपिल मुनेर्मतम् आत्मयोग गुह्यम् भगवती कृतोधि सुपर्णकेतौ उपलभ्यते भगवत्पद भगवत्पद पदारविन्दम् इति श्रीमद्भागवत महापुराणे परमहंसं संहितायां वैयासिक्यां द्वितीयस्कन्दे कपिलोपाख्यानं नाम त्रयोत्रिंशदोऽध्यायः समाप्तः अथो तृतीयस्कन्दो इति तृतीयस्कन्दो समाप्तः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाद् भवेत् असतो मा सद्गमयो तमसो मा ज्योतिर्गमयो मृतोर्मा मृतोर्गमयो रावीरावीर्म एधि वाञ्छकल्पतरुवश्य कृपा सिन्धुभ्यो वच पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः।